सातवा अध्याय काढा. ओम श्री परमात्मने नमः. ओम श्री परमात्मने नमः. अथ सप्तमोऽध्यायः. श्रीभगवानुवाच. श्रीभगवानुवाच. मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं माम् यथा ज्ञास्यसि तच्छृणु. ज्ञानं तेऽहं सविज्ञानम् वक्ष्याम्यशेषतः. मिदं वक्ष्याम्यशेषतः. यज्ञात्वा नेह भूयोऽन्यत्. यज्ञात्वा नेह भूयोऽन्यत्. ज्ञातव्यमवशिष्यते. ज्ञातव्यमवशिष्यते. मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये. यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः. भूमिरापो नलो वायुः खं मनो बुद्धिरेव च. अहंकार इति यम्मे भिन्ना प्रकृतिरष्टधा. अपरेयमितस्त्वन्या प्रकृतिं विद्धि मे पराम्. जीवभूतां महाबाहो येदं धार्यते जगत्. एतद्योनीनि भूतानि सर्वाणीत्युपधारय. अहं कृष्णस्य जगतः प्रभवप्रलयस्तथा. मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय. मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव. रसोऽहमप्सु कौन्तेय प्रभास्मि शशि सूर्ययोः. प्रणवः सर्ववेदेषु शब्दखे पौरुषं नृषु. पुण्योगन्धपृथिव्यां च तेजश्चास्मि विभावसो. जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु. बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्. बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामः. बलं बलवतां चाहं कामरागविवर्जितं. धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ. ये चैव सात्विका भावा राजसास्तामसाश्रये. मत्त एवेति तान् विद्धि.
तेषु ते मयि तद्वं तेषु ते मयि त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी एषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमः मायया परुतज्ञाना आसुरं भावमाश्रितः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन अर्थो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ येषां ज्ञानि नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थ अहं स च मम प्रियः उदाराः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति महात्मा सुदुर्लभः प्रपद्यन्ते देवताः तं नियमास्थाय प्रकृत्यानियता स्वया यो यां तनुभक्तः श्रद्धयार्चितुमिच्छति तस्याचलां श्रद्धा मामेव विदधाम्यहम् सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितानितान् अन्तवन्तु फलं तेषां तद्भवत्यल्पमेधसा देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते वामबुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छादेशसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोह सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ये द्वन्द्वमोह
द्वन्द्वमोह निर्मुक्ता ये द्वन्द्वमोह निर्मुक्ता भजन्ते मां दृढव्रतः भजन्ते मां दृढव्रतः जरामरणमोक्षाय जरामरणमोक्षाय मामाश्रित्य यतन्ति ये। मामाश्रित्य यतन्ति हे ब्रह्म तद्विदुकृत्स्न हे ब्रह्म तद्विदु कृष्ण अध्यात्मं कर्म चाखिलम् अध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मा साधिभूतादिदैवं मा साधियज्ञं च ये विदुः साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मा प्रयाणकालेऽपि च माम् ते विदुर्युक्तचेतसः ते दुर्युक्तचेतसः ते विदुर्युक्तचेतसः ते दुर्युक्तचेतसः ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीता श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रीकृष्णार्जुन संवादे ज्ञान विज्ञान योगो नाम नाम सप्तमोऽध्यायः सप्तमोऽध्यायः।